शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वाम् आराध्यां हरिहर विरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृत पुण्यः प्रभवति तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकान् विकलं वहत्येनं शौरिः कथमपि सहस्रेण शिरसा हरः संक्षुद्यैनं भजति भसिदो धूळनविधिम् अविद्यानाम् अन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनय भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वाम् आराध्य प्रणत जन सौभाग्य जननीं पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयन लेह्येन वपुषा मुनीनामप्यन्तः प्रभवति मोहाय महतां धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते क्वणत्काञ्चीदामा करिकलभकुम्भस्तननता परिक्षीणा मध्ये परिणत शरच्चन्द्रवदना धनुर्बाणान् पाशं शृणिमपि दधाना करतलैः पुरस्तादासाम्नः पुरमथितुः आहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपोप वनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं महीमूलाधारे कमपि मणिपुरे हुतवगं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सगरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभम् अध्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भो नवभिरपि मूल प्रकृतिभिः चतुश्चत्वारिंशत् वसुधरकला शत्रुवलय त्रिरेखाभिः सार्धं तव चरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्यात् अमरललनायान्ति मनसा तपोभिः दुष्प्रभामपि गिरिशसायुज्य पदवीं नरं वश्येयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचया हठात् तृट्यत्काञ्चः विगलितदुकूला युवतयः क्षितौ 55 द्विसमधिकपञ्चाशदुदके उदाशे 62 चतुरधिकपञ्चाशदनिले दिवि 230 मनसि च 64 ये मयूखाः तेषामप्युपरि तव पादाम्बुजयुगम्
शरज्योत्स्ना शुद्धां शशियुत जटाजूटमकुटां वरत्रासत्राण स्फटिक घुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरि मधुरीणाः फणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्याः तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः धनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणिमणिमग्नां स्मरति यः भवन्त्यस्य वनहरिणशालीननयनाः सहोर्विश्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधः हरार्धं ध्यायेद्यः हरमहिषिते मन्मथकलां ससद्यः संक्षोभं नयति वनिता इत्यति लघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगां किरन्ती मङ्गेभ्यः किरणरिकुरुम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरभ्लुष्टान् दृष्ट्या सुखयति सुधाधार सिरया तटिल्लेखा तन्वीं तपन शशि वैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तः दधति परमानन्दलहरीं भवानि त्वं दासे मयि वितर दृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वम् इति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भो अपरमपि शङ्के कृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीश स्थिरयति सदा पूर्वः सर्वं तदिदम् अनुगृह्णाति च शिवः तवाज्ञाम् आलम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहन मणिपीठस्य निकटे स्थिता ह्येते शश्वत् मुकुलितकरोतं समकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विदतिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सती त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षण्यक्रमणम् अशनात्याहुतिविधिः प्रणामः संवेशः सुखमखिलम् आत्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मे विलसितम् सुधामभि आस्वाद्य प्रतिभय जरा मृत्युहरिणीं विपद्यन्ते विश्वे विधिशतमहात्या दिविशदः करालं यक्ष्वेलं
कबलितवतः कालकलना न शम्भुः तन्मूलम् तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चम् परिहरपुरः कैटभविदः कठोरे कोटीरे स्खलसि जगिजम्भारिमकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तेर्विजयते स्वदेहोद्धूताभिः ऋणिभिः अणिमाद्याभिः अभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो महासंवर्धाग्निः विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितस्तत्तत्सिद्धि प्रसव परतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धात् अखिल पुरुषार्थैक घटना स्वतन्त्रं ते तन्त्रं क्षितितलम् अवातीतरदिदम् शिवशक्तिः कामः क्षितिरथर विशीतकिरणः स्वरोऽहं सुशक्रः तदनु च परामारहरयः अमीकृल्लेखाभिः तिसृभिः अवसानेषु घटिता भजन्ते वर्णस्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं हृदयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधारा कुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत्ययम् उभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापत्वं भूमिः त्वयि परिणतायां नहि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्थं तपन शशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनाम् अविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवीमपि शिवसमान व्यवसितां ययोः कान्त्यायान्त्याः शशिकिरणसारूप्य सरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत् संवेत् कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदा लाभात् अष्टादश गुणित विद्या परिणतिः यदा दत्ते दोषात् गुणमखिलम् अद्भ्यः पयैव तव स्वाधिष्ठाने उतवगमधिष्ठाय निरतं तमीडे संवर्तं जननि महती तां च समयाम् यदा लोके लोकान् दहति महसि क्रोधगलिते दयाद्राया दृष्टिः शिशिरम् उपचारं रचयति तडित्वन्तं शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरण परिणद्धेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सगसमययालास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्याम् एताभ्याम् उदयविधिम् उद्दिश्य दयया सनाताभ्यां यज्ञे जनकजननीम जगदिदम्
गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायात् झुरणशबलं चन्द्रशकलं धनुःशौनासीरं किमिति न निबध्नाति धिषणां धुनोतु ध्वान्तं नः तुलितदलितेन्दीवरवनं घनस्निग्धस्रक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजम् उपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमथनवाटी विटपिनां तनोतु क्षेमं नः तव वदन सौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्त सरणिः वगन्ति सिन्दूरं प्रबलकबरी भारतिमिर द्विषां बृन्दैर्बन्दीकृतम् इव नवीनार्ककिरणम् अरालैः स्वाभाव्यात् अलिकलभसश्रीभिः अलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदगन चक्षुः मधुलिहर ललाटं लावण्यद्युति विमलम् आभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यासन्यासात् उभयमपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्ये तरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहः सूते सव्यं तव नयनमर्कात्मकतया त्रिया मां वामं ते सृजति रजनी नायकतया तृतीया ते दृष्टिः दरदलित हेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोः अन्तरचरीं विशाला कल्याणी स्फुटरुचिः अयोध्या कुवलयैः कृपाधारा किमपि मधुरा आभोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नाम व्यवहरण योग्या विजयते कवीनां सन्दर्भ सबकमकरन्दैकरसिकं कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनं किञ्चिदरुणं शिवे शृङ्गाराद्रा तदितरजने कुत्सनपरां सरोषा गङ्गायां गिरिशनयने विस्मयवती हराहिभ्यो भीता सरसिरुगसौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुदैव पक्ष्माणि ददति पुराम्भेत्तुच्चित्त प्रशमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तं सकलिके तव आकर्णकृष्ट स्मरशरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्र त्रितयमिदम् ईशानदयिते पुनः स्रष्टुं देवान् दृगिणहरिरुद्रान् उपरतान् रजःसत्त्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीन हृदये दयामित्रैर्नेत्रैः अरुणधवल श्यामरुचिभिः न दस्योणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेद्याहुः सन्तो धरणिधर राजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के
परिकृत निमेषास्तव दृशः तवापर्णे कर्णे जपनयन पैशून्य चकिता निलीयन्ते तोये नियतमनिमेषा शबरिकाः इयं च श्री भद्दच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दृशाद्रागी यस्या दरदलित नीलोत्पलरुचा ददीयां संदीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्म्ये वा समकर निपातो हिमकरः अरालं ते पालीयुगलम् अगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गः दिशति शरसन्धानधिषणम् स्फुरत्कण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्यतृह्यति अवनिरथम् अर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सुक्तिः अमृतलहरी कौशलहरीः पिबन्त्या शर्वाणि श्रवणचुलुकाभ्याम् अविरलं चमत्कारश्लाघा चलितशिरसः कुण्डलगणो क्षणत्कारैस्तारैः प्रतिवचनमाचष्टैव ते असौ नासावंशः तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकर निःश्वासगलितं समृद्ध्या यत्तासां बहिरपि समुक्ता मणिधरः प्रकृत्या रक्तायास्तव सुदति दन्तच्छदरुचेः प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलन रागात् अरुणितं तुलामद्यारोढुं कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालं तव वदन चन्द्रस्य पिबतां चकोराणामासीत् अतिरसतया चञ्चुजडिमाम् अतस्ते शीतांशोः अमृतलहरीम् आम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्चिकरिया अविश्रान्तं पत्युः गुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदत्तच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा प्रणेजित्वा दैत्यान् अपहृतशिरस्त्रैः कवचिभिः निवृत्तैः चण्डांश त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशद कर्पूरशकला विलीयन्ते मातः तव वदन ताम्बूलकबलाः विपञ्चा गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणी निचुलयति चोलेन निभृतं कराग्रेण स्पृष्टं तुगिनगिरिणा वत्सलतया गिरीशेन उदस्तं मुहुः अधरपानाकुलतया करग्राह्यं शम्भोः मुखमुकुरवृन्तं गिरिसुते कथं कारं ब्रूमः तव चुबुकम् औपम्यरहितं भुजाश्लेषा नित्यं
पुरदमयितुः कण्टकवती तव ग्रीवाधत्ते मुखकमलनाल श्रियमियं स्वतः श्वेता काला गुरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यदधो हारलदिका गले रेखातिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्ध प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविध मधुरराग आकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभव स्तौतिवदनैः नखेभ्यः सन्त्रस्यन् प्रथममथनात् अन्धकरिपोः चतुर्णां शीर्षाणां समम् अभयहस्तार्पणधिया नखानाम् उद्योतैः नवनलिनरागं विकसतां कराणां ते कान्तिं कथय कथयामः कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणं समं देवि स्कन्द द्विपवदन पीतं स्तनयुगं तवेदं नः खेदं हरतु सततं प्रस्नुतमुखं यदा लोक्य आशङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्ब परिमृशति हस्तेन झटिति अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपति पताके मनसि नः पिबन्तौ तौ यस्मात् अविदितवधूसङ्गरसिकौ कुमारावद्यापि द्विरदवदन क्रौञ्चदलनौ वहत्यम्बस्तम्बेर मदनुज कुम्भ प्रकृतिभिः समारब्धां भुक्ता मणिभिः अमलां हारलतिकां कुचा भोगो बिम्बाधर रुचिभिः अन्तश्य बलितां प्रतापव्यामिश्रां पुरदमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधर कन्ये हृदयतः वयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविड शिशु आस्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीयः कवयिता हर क्रोध ज्वालावलिभिः अवलीडेन वपुषा गभीरे तेनाभिः सरसि कृतसङ्गो मनसि जः समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत् कालिन्दी तनुतरतरङ्काकृति शिवे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्दात् अन्योन्यं कुचकलशयोः अन्तरगतं तनुभूतं व्योम प्रविशदिव नाभिं कुहरिणीं स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलाबालं कुण्डं कुसुमशरतेजो हुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेः गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेः नारीतिलक शनकैस्तृट्यत इव चिरं ते मध्यस्य त्रुटिततटिनीतीरतरुणा समावस्थास्तेम्नो भवतु कुशलं शैलतनये कुचौ सद्यस्विद्य तटघटितकूपासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गात् अलमिति वलग्नं तनुभुवा त्रिधा नद्धं देवी त्रिवलिलवली वल्लिभिरिव गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजात् नितम्बात् आच्छिद्य त्वयि हरणरूपेण निदधे
अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमती नितम्ब प्राग्भारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनक कदली काण्डपटली उभाभ्याम् ऊरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भ द्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्घेते विषमविशिखो बाणमकृत यदग्रे दृश्यन्ते दशशरफलः पादयुगली नखाग्रच्छत्मानः सुरमकुटशाणैकनिशिताः श्रुतीनां मूर्धानो दधति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ ययोः पाद्यं पाथः पशुपति जटाजूटतटिनी ययोर्लाक्षा लक्ष्मीः अरुणहरिचूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयति अत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रस्खलनम् अथ वैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितम् ईशानरिपुणा किमानी हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ परं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयदश्चित्रमिह किम् पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठी कर्परतुलां कथं वा बाहुभ्याम् उपयमनकाले पुरभिदा यदा दायन्यस्तं दिशति दयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोच शशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्थेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमग्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी अमन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दार स्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्चरणताम् पदन्यासक्रीडा परिचयम् इवारब्धुमनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणित चलात् आचक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं दृगिण हरिरुद्रेश्वर भृतः शिवस्वच्छच्छाया घटित कपट प्रच्छद पडः त्वदीयानां भासां प्रतिफलन रागा अरुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धि कुतुकम् अरालाकेशेषु प्रकृति सरला मन्दहसिते शिरीषाभाचित्ते दृशतु फलशोभा कुचतटे वृषं तन्वी मध्ये पृथुरुरसिजारोह विषये जगत्त्रातुं शम्भोः जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरा रातेः अन्तः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानाम् असुलभा तथा हेते नीताः शतमख
सखमुखा सिद्धिमतुलां तव द्वारोपान्तस्थितिभिः अणिमात्याभिः अमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरविधनैः महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामासङ्गः कुरवकतरोरपि असुलभः गिरामाहुर्देवी दृगिणगृहिणीम् आगमविदो हरेः पत्नीं पद्मां हरसहचरीम् अद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सीम महिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी कदा काले मातः कथय कलित आलक्तकरसं पिबेयं विद्यार्थी तव चरण निर्णेजन जलं प्रकृत्या मूकानामपि च कविता कारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसतां सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतिः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिक्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकर नीराजनविधिः सुधासूतेश्चन्द्रोपल जललवैरर्घ्यरचना स्वकीयैरम्बोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियं शुभम्।